वसुदेवसुतं देवं कंसचारूणमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् अतसी पुष्पसङ्कशं हरनुपूरशोभितां रत्नकङ्कणकेयूरां कृष्णं वन्दे जगद्गुरुं कुटिललकासंयुक्तां पूर्णचन्दनिबाणनं विलसत्कुण्डलधरं देवं कृष्णं वन्दे जगद्गुरुं मन्दारगन्धसंयुक्तां चारुहासं चतुर्भुजं ब्रह्मिपिञ्चाम्बचूडाङ्गं कृष्णं वन्दे जगद्गुरुम् उत्पलापद्मपत्राक्षं नीलजिमुत्तसन्निभां यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुं रुक्मिणीकेलिसंयुक्तां पीताम्बरसुशोभिताम् आवाप्तुलसीगन्धं कृष्णं वन्दे जगद्गुरुं गोपिकानां कुचद्वन्द्वं कुङ्कुमाङ्कितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं श्रीवत्साङ्कं महोरस्कं वनमालविराजितां शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं कृष्णाष्टकम् इदं पुण्यं प्रातरुत्थाय पठेत् कोटिजन्म कृतं पापं स्मरेण विनश्यति।